ॐ श्रीगणेशाय नमः। अथ दशरथ प्रोक्तं श्रीशनैश्चरस्तोत्रम् विनियोगः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुहुसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्
गृहाद्गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्
लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय
नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुहुसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुहुसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति।
दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाके एकस्त्रिधारिग्यजुःसाममूर्तेस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते
नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीब्रह्माण्डपुराणे दशरथप्रोक्तं श्रीशनैश्चरस्तोत्रम्। अथ श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्।
नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मे भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मे भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मे भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव
तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा मर्त्यलोके भवान् प्रेतः संसारजनतारकः कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकं धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा मर्त्यलोके भवान् प्रेतः संसारजनतारकः कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकं धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः
अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो
यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा मर्त्यलोके भवान् प्रेतः संसारजनतारकः कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवा मर्त्यलोके भवान् प्रेतः संसारजनतारकः कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्
अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। अथ श्रीराहुस्तोत्रम्। अथ श्रीकेतुपञ्चविंशतिनाम स्तोत्रम्। केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दी च जैमिनेयो ग्रहाधिपः। गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः। प्रव्रज्यादो ज्ञानदश्च तीर्थयात्रा प्रवर्तकः। पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः। धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः। केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दी च जैमिनेयो ग्रहाधिपः। गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः। प्रव्रज्यादो ज्ञानदश्च तीर्थयात्रा प्रवर्तकः। पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः। धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः। केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दी च जैमिनेयो ग्रहाधिपः। गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः। प्रव्रज्यादो ज्ञानदश्च तीर्थयात्रा प्रवर्तकः। पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः। धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः। केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दी च जैमिनेयो ग्रहाधिपः। गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः। प्रव्रज्यादो ज्ञानदश्च तीर्थयात्रा प्रवर्तकः। पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः। धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः। केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक्।
चित्रयज्ञोपवीतधृक् तारागणविमर्दे च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक् तारागणविमर्दे च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक् तारागणविमर्दे च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक् तारागणविमर्दे च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक् तारागणविमर्दे च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः केतुः कालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः
सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयज्ञोपवीतधृक् तारागणविमर्दी च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विषरोगार्तिनाशनः प्रव्रज्यादो ज्ञानदश्च तीर्थयात्राप्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वकेतुप्रसादतः धनधान्यपशूनां च भवेद्वृद्धिर्न संशयः। श्रीस्कन्दपुराणे केतोः पञ्चविंशतिनामस्तोत्रम्।